श्रवण भवाय नमः आवाहयामि आसनं समर्पयामि श्री श्रवण भवाय नमः पादारविन्दयोः पाद्यं समर्पयामि श्री श्रवण भवाय नमः हस्तारविन्दयोः अर्घ्यं समर्पयामि श्री श्रवण भवाय नमः मुखे आचमनीयं समर्पयामि शिरस्मिता उपसारयेमि श्रीमा श्री श्रवण भवाय नमः शिरसि स्थापयामि इति सुब्रह्मण्येश्वर स्वामिनः शुद्धोदकस्नानम् आपोष्टामयो भवस्तानभुर्जेवात महेरणाय चक्षसे लोकस्य वदमो रसः तस्य वादेतेनः मुषसीरवमात्रः तस्मारङ्गवाहो यस्य क्षयाय जन्मदा आपो जनयदाचनः सुब्रह्मण्येश्वर स्वामिनः इति श्री प्रीतिकरशुद्धोदकस्नानं स्नापयामि। ॐ सहस्रशीरुषा पुरुषः सहस्राक्षः सहस्रपाद शभूमिं विश्वतो भूत्वा अद्यतिष्ठदशाङ्गुलम् पुरुष एवेदगुं सर्वं यद्भूतं यस्य भव्यम् उदाब्रह्मश्चेतानः ब्रह्मेणाधिरोहते पादोष्येहापवातानः ततो विश्वं जग्रामतो शासनानसने अभि तस्मात् विराजजायत विराजोऽधिपूरुषः स जातोऽच्युरिष्यताम् पश्चात् भूमिमदोग्रः यत्पुरुषेण हविषाम् देवायज्ञमदन्वदा वसन्तोऽस्यासीराज्यम् ग्रीष्मयुग्मशरद्भिः सप्तास्यासन् परिदयः त्रिसप्तसमिदकृताः देवायज्ञं तन्वानाः अवद्गन् पुरुषं पशुं तं यज्ञं परेश प्रोक्षन्नो पुरुषं जातमग्रः तेन देवाय चन्ता साध्यार्षयश्रये तस्माद्यज्ञासनबहुतः सम्पृतं वृषधाज्यं पशुगुस्ताविश्चक्रेवायव्यानो आरण्यान् ग्राम्याश्रये तस्माद्यज्ञासनबहुतः वृषस्सावानि जग्निरे चन्दाकं सजग्निरे तस्मात् यजस्तस्मादजायत तस्मादश्वाजायन्त एके चोपयादतः गावो जग्निरे तस्मात् जाता जावयः यत्पुरुषं विदुः अदिराव्यकल्पयन् मुखं किमस्य कौ बाहु कावो रूपादामुच्यते।